হেল্ল' এভৰিৱান, আজি আমাৰ ঘৰত বটুভৈৰৱ পূজা। এয়া ৰাতিপুৱাই এয়া মাহী আৰু মামী সকলোৱে মিলি পেলাই একদম পূজা সামগ্ৰী বনোৱাত পূৰা একদম লাগি গৈছে। পাচলি কটা, দোৰলা বনোৱা, পূৰা একদম কামত চব ব্যস্ত। আৰু এয়া হাঁহ ভোগ হ'ব, গোঁসাই ভোগ। আৰু এয়া খুব ধুনীয়াকৈ পূজা ভাগ চলি আছে, এয়া দেখিছে। ॐ कैलासं शिखिनं सीनं देवदेव जगद्गुरुं शङ्करं परिपश्यं पार्वती परमेश्वरं नामस्तं सततं पश्यस्ति अनुस्त्रवविग्रहितं बृहद्दारणकं नामं ऋषिशङ्करकीर्तिनं देवत्तं कथितं स्नेह सद्दिवोतुपभैरवं भैरवं भूतानाथस्सं भूतं भूतभावनां जान्तं जनस्प्रियां बटुकं बटुके सैथं हताङ्गं वरधारकं बुधैखं पशुपतिं दिग्भूतं परिसारकं नित्यदिगं वरं शौर्यं हरिं पङ्गुदूषणं प्रसन्दं सन्तिद्धराजं মহারাজ ভয়ানন্দ সুখবর্ধনাম। ॐ अग्निपदलितं वन्दे जातवेदं हुताशनं सुवर्णं वर्णं तमसं विश्वकमुखाम् ॐ वरुणमात्मे नमः। ॐ भूरि भुवस्सं भूरि भुवस्सं भूरि भुवस्स ॐ वरुणमात्मे नमः। इहागस्स इहागस्स इह। ओंकार बाबा निराकार।